श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र वर्तते युष्माकं पुरतः। शिवं करोति कल्याणम् आरोग्यं धनसम्पदम् मम शत्रुहितार्थाय संध्या ज्योतिर्नमोस्तुते। एतस्य श्लोकस्य पदच्छेदं वयं जानीमः। शिवं करोति कल्याणम् आरोग्यं धनसम्पदं मम शत्रुहितार्थाय। शत्रुहित अर्थाय इति पदविच्छेदः, किन्तु समस्तं पदमेव अस्ति। संधि विचारे अत्र विभागः अस्ति। संध्या ज्योतिः नमः अस्तु ते। इदानीम् अन्वयः एवं भवेत् इति जानीमः। शिवं कल्याणम् आरोग्यं धनसम्पदं करोति मम शत्रुहितार्थाय संध्या ज्योतिः ते नमः अस्तु। अत्र दीपं प्रज्वाल्य वयम् एनं श्लोकं गायामः। अयम् अर्थः अत्र विद्यते, बहु सुन्दरः अर्थः अस्ति। सन्ध्यासमये वयं दीपज्वालनं कुर्मः, यतः दिनं निर्गच्छति, रात्रिः आरप्स्यते, एतयोः मध्ये अस्पष्टता भवति। स्पष्टं द्रष्टुं वयं दीपस्य अग्नेः साहाय्यं स्वीकुर्मः। तस्मिन् समये दीपरूपेण अग्निः तत्र तिष्ठति, सः सर्वसाक्षिकं भवति। तं दीपं वयम् एवं प्रार्थयामहे, हे संध्या ज्योतिः ते नमः अस्तु, तुभ्यं प्रणामः इति। संध्या ज्योतिः शिवं करोति। संध्या ज्योतिः शिवं मंगलं करोति, कल्याणं करोति, शुभं करोति, पुनश्च आरोग्यं यच्छति। आरोग्यं स्वास्थ्यं च यच्छति संध्या ज्योतिः। धनं यच्छति, संपदं यच्छति, अर्थं च ऐश्वर्यं च करोति संध्या ज्योतिः। मम शत्रुहितार्थाय संध्या ज्योतिः मंगलम् उत्पादयति। तर्हि मम शत्रवः के? बहिः ये तिष्ठन्ति ते अत्यन्त बलयुताः शत्रवः नैव, ततोप्यधिक बलयुताः शत्रवः भवन्ति अस्मासु एव। काम क्रोध लोभ मोह मद मात्सर्यादयः वैरिणः शत्रवः भवन्ति। ते सर्वेपि शत्रवः शान्ताः भवन्तु मयि। मम कृते शान्तिं यच्छन्तु, सुखं यच्छन्तु। ते शत्रवः अहितं न कुर्वन्तु इति प्रार्थनया वयं दीपं प्रज्वालयामः। तस्मिन् अवसरे एनं श्लोकं वयं वदामः। अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। एकवारं श्लोकं गायामः। शिवं करोति कल्याणम् आरोग्यं धनसम्पदं मम शत्रुहितार्थाय संध्या ज्योतिर्नमोस्तुते। अत्र आरोग्यं धनसम्पदा इत्यपि पाठान्तरं वर्तते। धनसम्पदा आरोग्यं करोति संध्या ज्योतिः इति भावः अपि अस्ति। अस्तु, एनं श्लोकं कण्ठपाठं कुर्वन्तु, दीपज्वालनसमये गायन्तु। शुभमस्तु। धन्यवादः।